षष्ठिः याते हेतिर्मीढुष्टमहत्ते बभूवते धनुः तयास्मान् विश्वतत्त्वमयक्ष्मया परिद्भुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् गृणत्व विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशान्तपतये नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमस्तस्पिञ्जराय त्विषीमते पथीनाम् पतये नमो बभृशाय विव्याधिनेऽन्यानाम् पतये नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो भवस्य हेत्यै जगताम् पतये नमो रुद्राय तथाविने क्षेत्राणाम् पतये नमः सूताय हन्याय वनानाम् पतये नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो भुवन्तये वारिवत्कृतायौषधीनाम् पतये नमो उच्चैर्घोषाय स्कन्दयते पथीनाम् पतये नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः सहमानाय निर्व्याधिन आव्याधिनीनाम् पतये नमः कटुभाय निषङ्गिणे स्तेनानाम् पतये नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो निषेदवे परिचरायारण्यानाम् पतये नमः कृपाविभ्यो जिघाकुन्तभ्यो मुष्णताम् पतये